गुरुत्वं विस्तारं क्षितितरपदिः पार्वती निदम्बाताचित्य त्वयि करणरूपेण नितते अधस्ते विस्तीर्णो गुरुरयमशेषां वसुमती निदम्बप्राक्परस्तकयति लघुत्वं नयति च करीन्द्राणां शुण्डान् कनककदलीकाण्डपटलीम् उभाभ्याम् ऊराभ्याम् उपयमभिनिर्जित्य भवति सुवृद्धाभ्यां भक्त्युः प्रणतिकठिनाभ्यां गिरिसुते विदग्ने जानुभ्यां विपुधकरिकुम्भद्वयमसि पराजेतुं रुद्रं द्विगुणशरगर्पौ गिरिसुते निषङ्गौ जङ्गेते विषमविशिकोपाडमकृत यदग्रे तृष्यन्ते दशशरफलपादयुगले नगाग्रजन्मानग सुरमगुडशानैकनिशिता श्रुतीनां मूर्तानो तददितवयौ शेखरतया ममाप्येतौ मातः शिरसि दयया देहि शरणौ ययोर्वाद्यं पातः पशुपति जडाजूडतडिनी ययोर्लाक्षा लक्ष्मी अरुणगरिचूडा मणिरुचि नमो वागं ब्रूमो नयनरमणीयाय पदयो दवास्मै त्वन्त्वाय स्फुटरुचिरसलक्तकवते असूयत्यन्तं यदभिहननाय स्पृहयते पशूनामीशानग प्रमथवनकङ्केलितरवे मृषां कृत्वा गोत्र स्खलनमदवैलक्षणमितं ललाटे भर्तारं चरणकमले ताडयति ते चिरातन्दशल्यं दहनकृतमुन्मूलितवता तुलाकोडिकानै किलिकिलितमीशान रिपुना हिमानि हन्दव्यं हिमगिरिनिवासैकचतुरौ निशायां नेत्राणां निशिचरमपाकेशविशतौ वरं लक्ष्मीपात्रं श्रियमधिसृजन्तौ समयिनां सरोजं त्वत्पादौ जननि जयदर्चित्रमिह किम् पदं ते कीर्तीनां प्रमथमपदं देवि लिबतां कदं नीतं षड्भिः कठिनकमठीकर्परतुलां कदं वा बाहुभ्याम् उपयमनकाले पुरभिता यदा तायन्यस्तं त्रिशति दयमानेन मनसा नगैर्नागस्त्रीणां करकमलशङ्कोशशशिभिः तरूणां दिव्यानां हसत इव ते चण्डीशरणौ फलानि स्वस्तेभ्यः किशलयकराग्रेण ददतां दरिद्रेभ्यो भद्रां श्रियमनिशमग्नाय ददतौ तदा नेदीनेभ्यः श्रियमनिशमाशानुसदृशीम् अमन्तं सौन्दर्य प्रकरमकरन्दं विकरति दवास्मिन्मन्तार स्तबकशुभके यादुचरणे निमञ्जन्मञ्जीव करणचरण षड्चरणताम्।